विसंपूज्य शुभं करोति कल्याणम् आरोग्यं धनसंपदां विनाशाय दीपज्योतिर्नमोऽस्तुते महामुखसे सूर्यवणादित्यमहामुखसे महस्ते सदो महिमापणसनेद्धारेवमा सविता सूर्यनारायणाय नमः विष्णुस्वरूपे सूर्यनारायणाय नमः नमस्कारं कुरु मे शङ्खघण्टिकारचनम् पांचजन्याय विद्महे पवमानाय धीमहि तन्नो कारं करोमि गणपतिर्ध्यानम् भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जगत्राः स्थिरैरङ्गैस्तुष्टवागुंस्थानो बृहस्पतिर्महि देवहितं जदायुः स्वस्ति न इन्द्रो वृद्धशरवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं ददोमसि त्वमेव केवलं करतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं वचमि सत्यं वचमि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यानन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दादुर्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादीन्वरोच्चार्य वर्णादिस्तदनन्तरा अणुस्वारपरधरः हरधेन्दुलसिता तारेण रुद्धा एतत्तव मनुस्वरूपान् गकारः पूर्वरूपान् अकारो मध्यमरूपान् अनुस्वारश्चान्तरूपान् बिन्दुरुत्तररूपान् नादसन्धानां संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचरुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं च वै सुपूजितं भक्तानुकम्पिणं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्टादो प्रकृते पुरुषात् परम् एवं ध्यायते यो नित्यम्